नमस्ते प्रिय प्रेक्षकाः। अत्र अहं मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् अष्टाङ्गयोगः तल्सिद्धिप्रकारश्च इति चतुर्थदशकात् समुद्धृतः अन्तिमश्लोकः 15 श्लोकः अत्र पठामि। अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पदे सच्चिदात्मकभवद्गुणोदयात् उच्चरन्दमनिलेश पाहि माम्। अथ श्लोकस्य अस्य पदच्छेदः। अर्चिरादिगतिम् ईदृशीं व्रजन् विच्युतिं न भजते जगत्पदे सच्चिदात्मक भवद्गुणोदयान् उच्चरन्दम् अनिलेश पाहि माम्। अथ अन्वयः। हे जगत्पदे ईदृशीम् अर्चिरादिगतिं व्रजन् योगी विच्युतिं न भजते सच्चिदात्मक अनिलेश भवद्गुणोदयान् उच्चरन्दं मां पाहि। अस्य श्लोकस्य सारांशः। अयि लोकनाथ, इत्थम् अर्चिरादिषु सायुज्यप्राप्तिं लब्धः योगी पुनः अतीतजन्मनः पुनरावृत्तिं न अनुभवति। हे परमानन्दस्वरूप गुरुवायुपुरेश, भवतः सद्गुणान् सत्कीर्तिं च उच्चैस्तरं घोषयन्तं मां रोगात् पायात्। धन्यवादः।